गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। स्वायम्भुवो मनुरथो जनसर्कशीलो दृष्ट्वा महीम् असमये सलिले निमग्नां स्रष्टारमाभशरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजतिमव्यविनिर्मनिमग्ना स्थानं सरोज भव कल्पयदत्प्रजानाम् इत्येवमामेष कथितो मनुना स्वयंभूः अम्बोरुहाश तव पादयुगं व्यचिन्तीत् आहा विभो जलमगम्यपिपं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं चरणं यदोऽस्य नासाबुडा समभवस् शिशुकोलरूपी अङ्गुष्ठमात्रबभुरुत्पतितः परस्पुरस्तात् भूयोत कुम्भिसतृसः समजृम्भतास्त्वम् अप्रेतदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरदां विधिरगात् सह सूनुभिस्वैः कोसावसिन्त्य महिमां किटिरुत्थितो मे नासापुडात् किमु भवेत् अचिदस्य माया इत्यं विचिन्तयदि तातरिशैलमात्रः सत्यो भवन् किल जगज्जितघोरघोरम् तं ते निदानमुपकन्य जनस्तपस्ताः सत्यस्थिता च मुनयो नुनुवुर्भवन्तं तस्तोत्रहर्षुलमणाः परिणत्य भूयः तोयासयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधून्तमुरोमा प्रोक्षिप्त बालतिरवाङ्मुखघोरकोणः धूर्णप्रदीनजलदग परिपूर्णदक्ष्णा सोऽस्तॄन्मुनीन् शिशिरयन् अवधेरितत्वम् अन्तर्जलं तदनुशङ्कुलनक्रचक्रं प्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आवीक्ष्य भिक्षणरवेन रसातलस्तान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसादलान्ते सम्भेषितां जडिति कूडकिडिर्विभो त्वम् आबाधुकान् अविकणय्य सुरारिकेडान् तं शाङ्कुरेण वसुधाम् अददासलीलम् अप्युद्धरन्नदधरां दशनाक्रलग्न मुस्ताङ्गुराङ्गित इवादिकपीवरात्मा उत्तूदघोरसलिला जलते रुदञ्जन् क्रीडावरागवपुरस्वरपाहिरोगात् गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।